प्रधानमंत्री नरेंद्र मोदी आवहत् 35तमस्य प्रगत्युपवेशनस्य अध्यक्षताम्। 15 राज्यैः सम्बद्धाः नव परियोजनास्तेन समीक्षिताः। प्रधानमन्त्रिणा नरेंद्र मोदिनः विश्वार्थिक मंचस्य दावोस संवाद समारोहे सम्बोधनम्। समारोहे अखिल विश्वस्य उद्योगजगतः 400 शीर्षप्रतिनिधयः सहभागित्वम् आवक्ष्यन्ति। प्रधानमन्त्री नरेंद्र मोदी अद्य दिल्ल्याः करियप्पा ग्राउण्ड् स्थले राष्ट्रीय शिशुक्षु निकायस्य सभामेकां सम्बोधयिष्यति। अत्रान्तरे गार्ड ऑफ ऑनर इति सम्मानोपक्रमम् अतिरिच्य सांस्कृतिक कार्यक्रमाणाम् अपि आयोजनम् अत्र भविष्यति। गणतन्त्र दिवसावसरे कृषकाणां ट्रैक्टर यात्रावधौ सञ्जात हिंसाचरणस्य सर्वत्र निन्दा। प्रकरणे 25 प्राथमिक्याः पञ्जीकारिताः। दिल्ल्यारक्षिबलम् अपि प्रकरणमेतम् अभिलक्ष्य सावहितम् अस्ति। उपद्रविणः सम्यक् शास्तुं दिल्ल्यारक्षिबलं सज्जीभवति। भाजपादलेन गणतन्त्रदिवसावसरे हिंसाचाराय कांग्रेस दलम् आरोपितम्। प्रोक्तं यत् कांग्रेस दलं कृषकान् भ्रामयति। कांग्रेस दलं देशे वातावरणम् अशान्तिमयं करोति। कृषकघटनाम् आलक्ष्य राहुल गान्धी क्षमां याचतु। अमेरिकीयेन राष्ट्रपतिना जलवायु परिवर्तने ट्रम्पस्य नीतयः परिवर्तिष्यन्ते इति संकेतः प्रकाशितः। जलवायु परिवर्तनस्य समस्यां सम्मुखीकर्तुं नूतन कार्यविधिषु हस्ताक्षरणं विहितम्। प्रोक्तं समस्या समाधाने विलम्बः जातः। अभिवादये, अहमस्मि दिव्यानंद झाः। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेंद्र मोदी 35तमस्य प्रगत्युपवेशनस्य अध्यक्षताम् आवहत्। 15 राज्यैः सह सम्बद्धाः नव परियोजनाः तेन गतवासरे समीक्षिताः। तेन जनौषधि परियोजना अपि समीक्षिता। तेन एतत् सम्बद्धानां समस्यानां समाधानाय अधिकारिणः विनिर्दिष्टाः। प्रधानमंत्री नरेंद्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्य श्रव्य संवाद तंत्र माध्यमेन विश्वार्थिक मंचस्य दावोस संवाद समारोहं सम्बोधयिष्यति। अत्र समारोहे अखिल विश्वस्य उद्योग जगतः 400 शीर्षप्रतिनिधयः सहभागित्वम् आवक्ष्यन्ति। प्रधानमंत्री चतुर्थी औद्योगिक क्रान्तिः मानवता हिताय प्राविधिक्याः उपयोगः इति विषयम् अवलम्ब्य सत्रं सम्बोधयिष्यति। समारोहावसरे श्री मोदी मुख्य कार्यकारी अधिकारिभिः समम् अपि सम्भाषणं विधास्यति। प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ल्याः करियप्पा ग्राउण्ड् स्थले एनसीसी इति राष्ट्रीय शिशुक्षु निकायस्य सभामेकां सम्बोधयिष्यति। समारोहेऽस्मिन् गार्ड ऑफ ऑनर इति सम्मानोपक्रमम् अतिरिच्य एनसीसी शिशुक्षूणां पदसञ्चरणं च अतिरिच्य सांस्कृतिक कार्यक्रमाणाम् अपि आयोजनं भविष्यति। एनसीसी महानिदेशकः लेफ्टिनेंट जनरल तरुण कुमार आइचः असूचयत् यत् अशेष देशस्य 7 निदेशालयेभ्यः समागताः आहत्य 1000 संख्याकाः शिशिक्षवः अत्र समारोहे सहभागिताम् आवक्ष्यन्ति। अत्रावसरे रक्षामंत्री राजनाथ सिंहः, रक्षाकर्मी प्रमुखः जनरल विपिन रावतः, सेनात्रयस्य प्रमुखाश्च उपस्थिताः भविष्यन्ति। अत्रान्तरे दिल्ल्यां सञ्जात हिंसाचरणम् अभिलक्ष्य कतिपयैः कृषकसङ्घटनैः आन्दोलनाय तदीयं समर्थनं निराकृतम्। भारतीय कृषक संघस्य अध्यक्षः ठाकुरः भानुप्रताप सिंहः अवोचत् यत् दिल्ली घटनाम् अभिलक्ष्य असौ नितरां खिन्नः अस्ति। अतः साम्प्रतम् आन्दोलनमिदं नैव समर्थयिष्यति।
अत्रान्तरे केन्द्रीय संस्कृति मंत्री प्रह्लाद पटेलः अपि रक्तदुर्गे सञ्जातक्षतीनाम् आकलनं व्यदधात्। तेन सह संस्कृति मन्त्रालयस्य सचिवः भारतीय पुरातत्व सर्वेक्षण विभागस्य महानिदेशकः च उपस्थितौ आस्ताम्। वस्त्रमन्त्रालयेन जापानस्य निस्सेनकेन इति गुणवत्ता मूल्याङ्कन केन्द्रेण समं सम्मिल्य कार्याचरणस्य निर्णयः कृतोऽस्ति। निर्णयोऽयं जापानस्य आपणानुरूपं भारतीय वस्त्राणां गुणवत्तायाः वर्धनाय विहितः अस्ति। वस्त्रमन्त्री स्मृति ईरानी उक्तविषयके सन्धिपत्रे हस्ताक्षरणावधौ उपस्थिता अवर्तत। स्वीय सम्बोधने केन्द्रीय मन्त्री प्रावोचत् यत् वस्त्रोत्पादकाः सन्धेः लाभं प्राप्नुवन्तु। This MOU will pave way in creating awareness on various quality parameters being sought by the importers based in Japan and extending hand-holding support to Indian exporters to adopt and upgrade their systems and technology so as to enhance the quality of their products and satisfy the stipulation as required by the Japanese importers. Through this assembly, I urge the Indian textiles industry to take advantage of this partnership and look for improving exports to Japan, which is the third largest importer of textiles and apparel in the world. The combined effort between these two agencies will certainly spur growth in export of Indian textiles and apparels to the Japanese market. कोरोना प्रतिसंघर्षे भारतस्य संघर्षः अनारतं प्रचलति। तत्रैव सूच्यौषधाभियानम् अपि द्रुतगत्या प्रवर्तते। सूच्यौषधाभियानस्य 12 दिने प्रायः 3 लाख संख्याकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तम्। सद्यः प्राप्तां सूचनां यावत् आहत्य 20 लाख संख्याकाः लाभार्थिनः कोरोना सूच्यौषधं प्राप्तवन्तः। देशे कोरोना महामारीतः आरोग्यम् अवाप्तवतां संख्या समेध्य प्रायः 350,950,000 3,00,000 कोटिमिता संवृत्तास्ति। विगते 24 होरावधौ 20,313,000 रोगिणः स्वस्थीभूताः। तत्रैव स्वस्थताप्रतिशतता च आहत्य 96.91 परिमिता सञ्जाता। मृत्युमानम् अपि अनुक्रमम् अपचीयमानम् अस्ति। साम्प्रतं मृत्युमितिः 1.44 परिमितं वर्तते। तत्रैव विषाणोः प्रतिदर्श परीक्षणस्य सन्दर्भं पश्यामः चेत् भारतीय चिकित्सानुसन्धान परिषदानुसारं देशे जनवरी 26 दिनाङ्कं यावत् प्रायः 13,37,36,90,000 कोटि संख्याकानि कोरोना प्रारूप परीक्षणानि विहितानि। भाजपादलीयः नेता केन्द्रीय मन्त्री च प्रकाश जावडेकरः ट्रैक्टर यात्रा प्रदर्शनम् आलक्ष्य कांग्रेस दलं विनिन्दितवान्। केन्द्रीय मन्त्रिणा प्रोक्तं यत् कांग्रेस दलं कृषकान् भ्रामयति, तेषु च आक्रोशं जनयति। तेन एतदपि प्रोक्तं यत् पंजाब कांग्रेस प्रशासनेन अपि अत्र सन्दर्भे निन्दनीयं कर्म आचरितम् अस्ति। कांग्रेस ने लगातार उकसाने का काम किया किसानों के आंदोलन में। पंजाब में उनकी सरकार है। राहुल गांधी लगातार केवल समर्थन नहीं कर रहे थे, उकसा रहे थे। सीए में भी ऐसा ही हुआ। कांग्रेस की रैली होती है, सड़क पर आने की वो उकसाते हैं और दूसरे दिन से सड़क पर आंदोलन शुरू होता है। वैसा ही ये भी आंदोलन है। प्रकाश जावडेकरो न्यगादीत् यत् विगते निर्वाचने अधिगत पराजयानन्तरं कांग्रेस दलं देशे वातावरणम् अशान्तिमयं करोति। केन्द्रीय मन्त्रिणा प्रोक्तमस्ति यत् दुरापादितां कृषक घटनाम् आलक्ष्य राहुल गांधी क्षमां याचतु। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां गतदिने एका मन्त्रणा समनुष्ठिता, यत्र मन्त्रिमण्डलेन शुष्क नारिकेलस्य पृथक् पृथक् उत्पादद्वये न्यूनतम समर्थनमूल्ये 75,300 मुद्रायाः संवर्धनस्य निर्णयः गृहीतोऽस्ति। कृषकाणाम् उत्पादनमूल्यापेक्षया वर्धितः राशिरयं 52% अधिकः अस्ति। तत्रैव वृत्ताकारस्य शुष्क नारिकेलस्य न्यूनतम समर्थनमूल्ये 300 मितस्य राशेः उद्घोषणा कृता अस्ति।
मन्त्रिमण्डलेन विहितेन उक्तनिर्णयेन देशस्य समुद्रतटवर्तिनः 12 राज्यानां लक्षाधिकाः कृषकाः लाभान्विताः भवितारः। अवधेयमस्ति यत् कृषकाः कोप्रा इति नारिकेलस्य विशिष्टे उत्पादने दीर्घकालतः लाभकारी मूल्यं समीहन्ते स्म इति ध्यात्वा केन्द्रीय मन्त्रिमण्डलेन स्वामीनाथन आयोगस्य परामर्शानुगुणं गतदिने उक्तनिर्णयः विहितः। अमेरिकीयेन राष्ट्रपतिना जो बाइडेन इत्यमुना जलवायु परिवर्तने ट्रम्पस्य नीतयः परिवर्तिष्यन्ते इति संकेतः प्रकाशितः। जलवायु परिवर्तनस्य समस्यां सम्मुखीकर्तुं नूतनकार्यविधिषु हस्ताक्षरणं तेन विहितम्। प्रोक्तं च यत् समस्या समाधाने प्रागेव विलम्बः जातः। मंगलवासरे गणतंत्र दिवसावसरे कृषकाणां ट्रैक्टर यात्रावधौ संजात हिंसाचरणस्य सर्वत्र निन्दा भवति। दिल्ल्यारक्षिबलम् अपि प्रकरणमिदम् अभिलक्ष्य सावहितम् अस्ति। अपि च उपद्रविणः सम्यक् शास्तुं दिल्ल्यारक्षिबलं सज्जीभवति। प्रदर्शनयात्रावधौ हिंस्रघटनायाम् अधुनावधि 300अधिकाः रक्षिबलभटाः व्रणिताः जाताः। रक्षिबलेन दिल्ल्याः भिन्नेषु रक्षिस्थात्रेषु हिंसाचरणघटनाः अभिलक्ष्य नैकाः प्राथमिक्याः पञ्जीकारिताः। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।